श्रीनारायणस्तोत्रम्। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनेः शिवाद्यायि शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋग्यजुःसामवक्त्राय अथर्वशिरसे नमः। हृषीकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तार्क्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हरयेथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे सम्भवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च समाय च जिष्टवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हरयेथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय शुष्मिणे बृहद्दुःख्यसुषेणाय युग्मे दुन्दुभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्तायि ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरणाय शरण्याय शक्तेष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देवदेवेश कोऽप्यजोऽसि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनेः शिवाद्यायि शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय। सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋग्यजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तार्क्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हरयेथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे सम्भवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च समाय च जिष्टवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हरयेथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय शुष्मिणे बृहद्दुःख्यसुषेणाय युग्मे दुन्दुभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्तायि ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरणाय शरण्याय शक्तेष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देवदेवेश कोऽप्यजोऽसि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनेः शिवाद्यायि शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋग्यजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तार्क्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हरयेथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे सम्भवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च समाय च जिष्टवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हरयेथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय शुष्मिणे बृहद्दुःख्यसुषेणाय युग्मे दुन्दुभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्तायि ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरणाय शरण्याय शक्तेष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देवदेवेश कोऽप्यजोऽसि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनेः शिवाद्यायि शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋग्यजुःसामवक्त्राय अथर्वशिरसे नमः। हृषीकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तार्क्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हरयेथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे सम्भवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय। स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च समाय च जिष्टवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हरयेथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय शुष्मिणे बृहद्दुःख्यसुषेणाय युग्मे दुन्दुभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्तायि ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरणाय शरण्याय शक्तेष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देवदेवेश कोऽप्यजोऽसि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनेः शिवाद्यायि शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋग्यजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तार्क्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हरयेथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे सम्भवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च समाय च जिष्टवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हरयेथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय शुष्मिणे बृहद्दुःख्यसुषेणाय। युग्मे दुन्दुभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्तायि ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरणाय शरण्याय शक्तेष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देवदेवेश कोऽप्यजोऽसि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनेः शिवाद्यायि शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋग्यजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तार्क्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हरयेथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे सम्भवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च समाय च जिष्टवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हरयेथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय शुष्मिणे बृहद्दुःख्यसुषेणाय युग्मे दुन्दुभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे। धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्तायि ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरणाय शरण्याय शक्तेष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देवदेवेश कोऽप्यजोऽसि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनेः शिवाद्यायि शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋग्यजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तार्क्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हरयेथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे सम्भवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च समाय च जिष्टवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हरयेथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय शुष्मिणे बृहद्दुःख्यसुषेणाय युग्मे दुन्दुभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय। धर्मसेनाय रोधसे मुनये ज्वरमुक्तायि ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपोब्रह्मनिधानाय युगपर्यायिणे नमः। शरणाय शरण्याय शक्तेष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देवदेवेश कोऽप्यजोऽसि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनेः शिवाद्यायि शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋग्यजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तार्क्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हरयेथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे सम्भवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च समाय च जिष्टवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हरयेथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय शुष्मिणे बृहद्दुःख्यसुषेणाय युग्मे दुन्दुभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्तायि ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपोब्रह्मनिधानाय युगपर्यायिणे नमः। शरणाय शरण्याय शक्तेष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देवदेवेश कोऽप्यजोऽसि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां। स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। इति श्रीमन्महाभारते अनुशासनपर्वणि नारायणस्तोत्रं सम्पूर्णम्।